श्री गणेशाय नमः। श्री हनुमते नमः। अथ हनुमतस्तोत्रम्। ॐ आञ्जनेयाय विद्महे रामदूताय धीमहि तन्नो यजः प्रचोदयात्। ॐ श्री हनुमते नमः। अथ स्तोत्रम्। ॐ पवमानसुतं वीरं बलिष्ठं बलदायकं पाथोद्धितारणं भीमं हनुमन्तं नमाम्यहम्। अणिमाद्यष्टसिद्धिं च आरोग्यबुद्धिदायिनम् अस्मान् प्रभावं तम् आञ्जनेयं नमाम्यहम्। अवरम्बरभक्ताग्रं प्राञ्जलिर्प्रार्थनावरं वररागलयज्ञं तं मरुज्जातं नमाम्यहम्। रामभक्तिमुदाल्पावं भक्तिसागरपारगं नामध्यानसमाधिस्थं मारुतिं प्रणमाम्यहम्। सीताराममहत्प्रेष्ठं सीताहृच्छिद्रशामनं सीतारामपरानिष्ठं महावीरं नमाम्यहम्। वाक्शौष्ठवातिनैपुण्यं महामेधाविलासिनं वाक्शब्दस्वरमाधुर्यं वातात्मजं नमाम्यहम्। गीतासुस्वरसानन्दम् आनन्दवाष्पकण्ठिनं अतिमाधुर्यगायन्तं वायुपुत्रं नमाम्यहम्। रामनामफलासंतं नामकीर्तनतन्मयं त्यागराजकृतिप्रीतं रामभक्तं नमाम्यहम्। नवव्याकरणाभिज्ञं तत्त्वसुज्ञानपण्डितं नवेतन्नुतिसान्निध्यं नमस्कर्यं प्रणौम्यहम्। त्यागराजगुरुस्वामी शिष्यापुष्पाकृपाकरं कष्टाधिवारणं वन्दे इष्टेष्टिसिद्धिपूरणम्। वानरश्रेष्ठरत्नं तं रामभक्तिरसार्णवं पाठितश्लोकसङ्गीतं परमानन्दमङ्गलम्। मङ्गलं रामदूताय कपीसाय सुमङ्गलं मङ्गलं भक्तिवन्द्याय आञ्जनेयाय मङ्गलम्। मङ्गलं भक्तिवन्द्याय आञ्जनेयाय मङ्गलम्। इति श्री हनुमत स्तोत्रम्। श्री हनुमत चरणार्पणमस्तु। ॐ श्री हनुमते नमः। अथ श्री हनुमत रक्षास्तोत्रम्। प्रणम्य श्री गणेशं च श्रीरामं मारुतिं तथा रक्ष्यामि मां पठेत् प्राज्ञः श्रद्धा भक्तिसमन्वितः। शिरो मे हनुमान् पातु भालं पवननन्दनः आञ्जनेयो दृशो पातु रामचन्द्रप्रियश्रुति। घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः। स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान्। मध्यं पातु महातेजाः नाभिं सागरलङ्घनः रामदूतः कटी पातु शक्तिनी राक्षसेन्द्रजित्।
ऊरुपुच्छबलः पातु भीमगर्वापहारकः जानुने श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्ष्यकः हनुमान् पातु मे कायं मकरध्वजजन्मदः एतां रुद्रबलोपेतां रक्ष्यां यः सुकृती पठेत् स दीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत् स दीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत् इति श्री हनुमत रक्षा स्तोत्रम् श्री हनुमत चरणार्पणमस्तु। हं हनुमते नमः। श्रीमङ्गलाय नमः। अथ ऋणमोचकमङ्गलस्तोत्रम्। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्माविरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अङ्गारकमहाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृण्मासु विनाशय ऋणरोगादिदारिद्र्यं ये चान्ये अपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन गृहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् ततः एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति अपरो धनदो युवा महतीं श्रियमाप्नोति यपरो धनदो युवा इति श्री स्कन्दपुराणे भार्गवप्रोक्तं ऋणमोचकमङ्गलस्तोत्रम् श्रीमङ्गलार्पणमस्तु। ॐ श्री हनुमते नमः। अथ हनुमतस्तोत्रम्। ॐ आञ्जनेयाय विद्महे रामदूताय धीमहि तन्नो यजः प्रचोदयात्। ॐ श्री हनुमते नमः। अथ स्तोत्रम्। ॐ पवमानसुतं वीरं बलिष्ठं बलदायकं पाथोधितारणं भीमं हनुमन्तं नमाम्यहम् अणिमाद्यष्टसिद्धिं च आरोग्यबुद्धिदायिनम् अस्मान् प्रभावं तम् आञ्जनेयं नमाम्यहम् अवरम्बरभक्ताग्रं प्राञ्जलिर्प्रार्थनावरं वररागलयज्ञं तं
मरुज्जातं नमाम्यहम् रामभक्तिमुदाल्पावं भक्तिसागरपारगं नामध्यानसमाधिस्थं मारुतिं प्रणमाम्यहम् सीताराममहत्प्रेष्ठं सीताहृच्छिद्रशामनं सीतारामपरानिष्ठं महावीरं नमाम्यहम् वाक्शौष्ठवातिनैपुण्यं महामेधाविलासिनं वाक्शब्दस्वरमाधुर्यं वातात्मजं नमाम्यहम् गीतासुस्वरसानन्दम् आनन्दवाष्पकण्ठिनम् अतिमाधुर्यगायन्तं वायुपुत्रं नमाम्यहम् रामनामफलासंतं नामकीर्तनतन्मयं त्यागराजकृतिप्रीतं रामभक्तं नमाम्यहम् नवव्याकरणाभिज्ञं तत्त्वसुज्ञानपण्डितं नवेतन्नुतिसान्निध्यं नमस्कर्यं प्रणौम्यहम् त्यागराजगुरुस्वामी शिष्यापुष्पाकृपाकरं कष्टाधिवारणं वन्दे इष्टेष्टिसिद्धिपूरणम् वानरश्रेष्ठरत्नं तं रामभक्तिरसार्णवं पाठितश्लोकसङ्गीतं परमानन्दमङ्गलम् मङ्गलं रामदूताय कपीसाय सुमङ्गलं मङ्गलं भक्तिवन्द्याय आञ्जनेयाय मङ्गलम् मङ्गलं भक्तिवन्द्याय आञ्जनेयाय मङ्गलम् इति श्री हनुमत स्तोत्रं श्री हनुमत चरणार्पणमस्तु। ओम श्री हनुमते नमः। अथ श्री हनुमत रक्षा स्तोत्रम्। प्रणम्य श्री गणेशं च श्रीरामं मारुतिं तथा रक्ष्यामिमां पठेत् प्राज्ञः श्रद्धा भक्तिसमन्वितः। शिरो मे हनुमान् पातु भालं पवननन्दनः आञ्जनेयो दृशो पातु रामचन्द्रप्रियश्रुति। घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः। स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान्। मध्यं पातु महातेजाः नाभिं सागरलङ्घनः रामदूतः कटी पातु शक्तिनी राक्षसेन्द्रजित्। ऊरुपुच्छबलः पातु भीमगर्वापहारकः जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः। पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्ष्यकः हनुमान् पातु मे कायं मकरध्वजजन्मदः। एतां रुद्रबलोपेतां रक्ष्यां यः सुकृती पठेत् स दीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। स दीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। इति श्री हनुमत रक्षा स्तोत्रम्। श्री हनुमत चरणार्पणमस्तु। हं हनुमते नमः। श्रीमङ्गलाय नमः। अथ ऋणमोचकमङ्गलस्तोत्रम्। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः
स्थिरासनो महाकायः सर्वकर्माविरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अंगारक महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृण्मासु विनाशय ऋणरोगादिदारिद्र्यं ये चान्ये अपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन गृहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् ततः एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति अपरो धनदो युवा महतीं श्रियमाप्नोति यपरो धनदो युवा इति श्री स्कंदपुराणे भार्गवप्रोक्तं ऋणमोचकमङ्गलस्तोत्रम् श्रीमङ्गलार्पणमस्तु। ओम श्री हनुमते नमः। अथ हनुमतस्तोत्रम्। ओम आंजनेयाय विद्महे रामदूताय धीमहि तन्नो यजः प्रचोदयात्। ओम श्री हनुमते नमः। अथ स्तोत्रम्। ओम पवमानसुतं वीरं बलिष्ठं बलदायकं पाथोधितारणं भीमं हनुमन्तं नमाम्यहम्। अणिमाद्यष्टसिद्धिं च आरोग्यबुद्धिदायिनम् अस्मान् प्रभावं तं आञ्जनेयं नमाम्यहम्। अवरम्बरभक्ताग्रं प्राञ्जलिर्प्रार्थनावरं वररागलयज्ञं तं मरुज्जातं नमाम्यहम्। रामभक्तिमुदाल्पावं भक्तिसागरपारगं नामध्यानसमाधिस्थं मारुतिं प्रणमाम्यहम्। सीताराममहत्प्रेष्ठं सीताहृच्छिद्रशामनं सीतारामपरानिष्ठं महावीरं नमाम्यहम्। वाक्शौष्ठवातिनैपुण्यं महामेधाविलासिनं वाक्शब्दस्वरमाधुर्यं वातात्मजं नमाम्यहम्। गीतासुस्वरसानन्दम् आनन्दवाष्पकण्ठिनम् अतिमाधुर्यगायन्तं वायुपुत्रं नमाम्यहम्। रामनामफलासंतं नामकीर्तनतन्मयं त्यागराजकृतिप्रीतं
रामभक्तं नमाम्यहं नवव्याकरणाभिज्ञं तत्त्वसुज्ञानपण्डितं नवेतन्नुति सान्निध्यं नमस्कर्यं प्रणौम्यहं त्यागराज गुरुस्वामी शिष्या पुष्पा कृपाकरं कष्टाधिवारणं वन्दे इष्टेष्टिसिद्धिपूरणं वानरश्रेष्ठरत्नं तं रामभक्तिरसार्णवं पाठितश्लोकसङ्गीतं परमानन्दमङ्गलम् मङ्गलं रामदूताय कपीसाय सुमङ्गलं मङ्गलं भक्तिवन्द्याय आञ्जनेयाय मङ्गलं मङ्गलं भक्तिवन्द्याय आञ्जनेयाय मङ्गलम् इति श्री हनुमत स्तोत्रं श्री हनुमत चरणार्पणमस्तु। ओम श्री हनुमते नमः। अथ श्री हनुमत रक्षा स्तोत्रम्। प्रणम्य श्री गणेशं च श्रीरामं मारुतिं तथा रक्ष्यामि मां पठेत् प्राज्ञः श्रद्धा भक्तिसमन्वितः। शिरो मे हनुमान् पातु भालं पवननन्दनः आञ्जनेयो दृशो पातु रामचन्द्रप्रियश्रुति। घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः। स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान्। मध्यं पातु महातेजाः नाभिं सागरलङ्घनः रामदूतः कटी पातु शक्तिनी राक्षसेन्द्रजित्। ऊरुपुच्छबलः पातु भीमगर्वापहारकः जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः। पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्ष्यकः हनुमान् पातु मे कायं मकरध्वजजन्मदः। एतां रुद्रबलोपेतां रक्ष्यां यः सुकृती पठेत् स दीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। स दीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। इति श्री हनुमत रक्षा स्तोत्रम्। श्री हनुमत चरणार्पणमस्तु। हं हनुमते नमः। श्रीमङ्गलाय नमः। अथ ऋणमोचकमङ्गलस्तोत्रम्। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्माविरोधकः। लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः। अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारक महाभाग
भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृण्मासु विनाशय ऋणरोगादिदारिद्र्यं ये चान्ये अपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन गृहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् ततः एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति अपरो धनदो युवा महतीं श्रियमाप्नोति यपरो धनदो युवा इति श्री स्कंदपुराणे भार्गवप्रोक्तं ऋणमोचकमङ्गलस्तोत्रं श्रीमङ्गलार्पणमस्तु। ॐ श्री हनुमते नमः। अथ हनुमतस्तोत्रम्। ॐ आञ्जनेयाय विद्महे रामदूताय धीमहि तन्नो यजः प्रचोदयात्। ॐ श्री हनुमते नमः। अथ स्तोत्रम्। ॐ पवमानसुतं वीरं बलिष्ठं बलदायकं पाथोधितारणं भीमं हनुमन्तं नमाम्यहम्। अणिमाद्यष्टसिद्धिं च आरोग्यबुद्धिदायिनम् अस्मान् प्रभावं तं आञ्जनेयं नमाम्यहम्। अवरम्बरभक्ताग्रं प्राञ्जलिर्प्रार्थनावरं वररागलयज्ञं तं मरुज्जातं नमाम्यहम्। रामभक्तिमुदाल्पावं भक्तिसागरपारगं नामध्यानसमाधिस्थं मारुतिं प्रणमाम्यहम्। सीताराममहत्प्रेष्ठं सीताहृच्छिद्रशामनं सीतारामपरानिष्ठं महावीरं नमाम्यहम्। वाक्शौष्ठवातिनैपुण्यं महामेधाविलासिनं वाक्शब्दस्वरमाधुर्यं वातात्मजं नमाम्यहम्। गीतासुस्वरसानन्दम् आनन्दवाष्पकण्ठिनं अतिमाधुर्यगायन्तं वायुपुत्रं नमाम्यहम्। रामनामफलासंतं नामकीर्तनतन्मयं त्यागराजकृतिप्रीतं रामभक्तं नमाम्यहम्। नवव्याकरणाभिज्ञं तत्त्वसुज्ञानपण्डितं नवेतन्नुतिसान्निध्यं नमस्कर्यं प्रणौम्यहम्। त्यागराजगुरुस्वामी शिष्यापुष्पाकृपाकरं कष्टाधिवारणं वन्दे इष्टेष्टिसिद्धिपूरणम्। वानरश्रेष्ठरत्नं तं रामभक्तिरसार्णवं पाठितश्लोकसङ्गीतं परमानन्दमङ्गलम्। मङ्गलं रामदूताय कपीसाय सुमङ्गलं मङ्गलं भक्तिवन्द्याय आञ्जनेयाय मङ्गलम्। मङ्गलं भक्तिवन्द्याय आञ्जनेयाय मङ्गलम्। इति श्री हनुमत स्तोत्रम्
श्री हनुमत चरणार्पणमस्तु। ओम श्री हनुमते नमः। अथ श्री हनुमत रक्षा स्तोत्रम्। प्रणम्य श्री गणेशं च श्रीरामं मारुतिं तथा रक्षामिमां पठेत् प्राज्ञः श्रद्धा भक्ति समन्वितः। शिरो मे हनुमान् पातु भालं पवननन्दनः। आञ्जनेयो दृशो पातु रामचन्द्र प्रियश्रुति। घ्राणं पातु महावीरो मुखं लक्ष्मण प्राणदः। जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः। स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः। करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान्। मध्यं पातु महातेजाः नाभिं सागरलङ्घनः। रामदूतः कटी पातु शक्तिनी राक्षसेन्द्रजित्। ऊरुपुच्छबलः पातु भीमगर्वापहारकः। जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः। पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्ष्यकः। हनुमान् पातु मे कायं मकरध्वजजन्मदः। एतां रुद्रबलोपेतां रक्षां यः सुकृती पठेत्। सदीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। सदीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। इति श्री हनुमत रक्षा स्तोत्रम्। श्री हनुमत चरणार्पणमस्तु। हं हनुमते नमः। श्रीमङ्गलाय नमः। अथ ऋणमोचकमङ्गलस्तोत्रम्। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः। स्थिरासनो महाकायः सर्वकर्माविरोधकः। लोहितो लोहिताक्षश्च सामगानां कृपाकरः। धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः। अङ्गारको यमश्चैव सर्वरोगापहारकः। वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत्। ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं। कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः। न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारक महाभाग भगवन् भक्तवत्सल। त्वां नमामि ममाशेष मृण्मासु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये अपमृत्यवः। भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्रदुराराध्य भोगमुक्तजितात्मनः। तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात्। विरञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा। तेन त्वं सर्वसत्त्वेन गृहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् ततः। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं। महतीं श्रियमाप्नोति अपरो धनदो युवा।
महतीं श्रियमाप्नोति यपरो धनदो युवा। इति श्री स्कंदपुराणे भार्गव प्रोक्तं ऋणमोचकमङ्गलस्तोत्रम्। श्रीमङ्गलार्पणमस्तु। ओम।